वेलकम टू ईपीजी पाठशाला भवद्भ्यः सर्वेभ्यः स्वागतम्। अद्य क्रियमाणे पाठे एचोयवायावः इति सूत्रम् अधिकृत्य शेखरे कृतो विचारः। वान्तोयि प्रत्यये इति सूत्रं तस्य शेखरकृतो विचारः। गोर्यूतौ छन्दस्य उपसंख्यानम् अध्वपरिमाणे च इति वार्तिकद्वयम् तथा धातोस्तन्निमित्तस्यैव इति सूत्रम् अधिकृत्य शेखरस्थो विचारः। एते विषयाः भवन्ति। प्रथमम् एचोयवायावः इति सूत्रम्। एचोयवायावः वान्तोयि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे इति सूत्रैः गोर्यूतौ छन्दस्य उपसंख्यानम् अध्वपरिमाणे च इति वार्तिकाभ्यां च अय् अव् आय् आव् इत्येते आदेशाः विधीयन्ते। एकारस्य अयादेशः, ओकारस्य अवादेशः, ऐकारस्य आयादेशः, औकारस्य आवादेशः इति क्रमेण आदेशाः भवन्ति। तत्र कौमुद्याम् एचोयवायवः इति सूत्रस्य वृत्तिः एवं भवति। एचः क्रमात् अय् अव् आय् आव् आदेशाः स्युः अचिपरे इति। अत्र क्रमात् इति पदेन यथासंख्यमनुदेशः समानाम् इति परिभाषायाः प्रवृत्तिरत्र वर्तते इति सूचितम्। स्थानेन्तरतमः इति परिभाषया अत्र व्यवस्था भवति इति तु सिद्धान्तः। कथम् इति चेत् तत्र यथासंख्यमनुदेशः समानाम् इति सूत्रस्य प्रवृत्तिं प्रति का युक्तिः? एचः चत्वारः ए ओ ऐ औ तथा अयवायावः अपि चत्वारः तथा च समसम्बन्धिविधित्वात् यथासंख्यसूत्रेण निर्वाहः इति। तथा हि यथासंख्यमनुदेशः समानाम् इति सूत्रे किम् उदाहरणम् इति प्रश्नस्य एचोयवायावः इति उत्तरं भाष्येऽपि दत्तं। परन्तु अत्र सिद्धान्तपक्षः कः इत्युक्ते उदात्तानुदात्तस्वरित अनुनासिक्य गुणवशात् एचः षट् षट् विद्यन्ते। एकारः षट्, ओकारः षट्, ऐकारः औकारश्च तथा षट् षट् विद्यन्ते। तथा अयवायावोऽपि अय् अव् आय् आव् एतेपि न चत्वारः किन्तु एकैकस्य षट् षट् भेदाः भवन्ति। तेषां क्रमे विनिगमनाभावात् इत्युक्ते एकारः षट्, ओकारः षट् इत्येवं तत्र कीदृशस्य एकारस्य कीदृशः अय् अथवा कीदृशः ओकारस्य कीदृशः अव् इत्यत्र क्रमे विनिगमनाभावात् यद्यपि एकारस्य अय् इति क्रमेण सिद्ध्यति तथापि षट्सु एकारेषु कस्य एकारस्य षट्सु अयुषु कः अय् इत्यत्र निर्णये विनिगमन अभावात् यथासंख्यसूत्रेण निर्वाहो न भवति। तस्माद् अवश्यमत्र स्थानेन्तरतमपरिभाषा आश्रयणीया भवति। तत्र एकारे ओकारे च विद्यमानः अवयवभूतः अकारः संवृतः। एकारे अकारः, ओकारे च अकारो विद्यते, सः अकारः संवृतः अकारः। ऐकारे औकारे च विद्यमानः अकारः विवृतः। अयमेव भेदः। एदैतोः एकारस्य ऐकारस्य च यकारेण तालुस्थानतः साम्यमस्ति। तथा ओकारस्य औकारस्य च वकारेण ओष्ठस्थानतः साम्यं वर्तते। तस्मात् एकारस्य संवृत आकारविशिष्टः अयादेशः, ओकारस्य तादृशः
नाम संवृताकारविशिष्टः अवादेशः, ऐकारस्य विवृताकारविशिष्टः आयादेशः, औकारस्य विवृताकारविशिष्टः आवादेशः इति तत्र लभ्यते। यथासङ्ख्यसूत्रे किम् उदाहरणम् इति प्रश्नस्य एजोऽयवायवः इति यदा भाष्ये उत्तरं दत्तं तत्रैव तदुत्तरमेव भाष्यकारः आह स्थानेन्तरतमसूत्रेण अत्र व्यवस्था इति। एकारे ओकारे च विद्यमानस्य अकारस्य संवृतत्वम् इत्यादि विषये च यथासङ्ख्यसूत्रभाष्यमेव प्रमाणं। नाम एकारे विद्यमानः अकारः संवृतः, ओकारे विद्यमानः संवृतः, ऐकारे औकारे च विद्यमानः विवृतः इत्यत्र यथासङ्ख्यमनुदेशसमानमिति सूत्रस्थं भाष्यमेव प्रमाणम् इति। इदानीं वान्तो इ प्रत्यये इति सूत्रम्। इ प्रत्यये इत्यस्य यकारादौ प्रत्यये इत्यर्थः उच्यते। कथं सोऽर्थः सिद्ध्यति इति चेत् येन विधिस्तदन्तस्य इति परिभाषा विद्यते। तदनुसारेण अचो यत् इत्यादौ अच् इति पदस्य अजन्तः इत्यर्थः। अयमेव तदन्तविधिरित्युच्यते। येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः तत्र विधीयते। इ प्रत्यये तस्मान्नुडचि इत्यादौ तु इ इत्यत्र यकारः यकारस्य यकारादिः इत्यर्थः। एवम् अच् इत्यस्य अजादिः इत्यर्थः। तदन्तविधेः अपवादो भवति तदादिविधिः। तदन्तविधिविधायकं सूत्रं भवति येन विधिस्तदन्तस्य, तदपवादत्वेन यस्मिन् विधिस्तदादावल्ग्रहणे इति वार्तिकं पठितं तद् येन विधिस्तदन्तस्य इति सूत्रस्य भाष्ये। यत्र विशेषणत्वेन सप्तम्यन्ततया वर्णग्रहणं भवति, यत्र विशेषणत्वेन सप्तम्यन्ततया वर्णग्रहणं भवति तत्र तदादिविधिः। यथा अत्र इ प्रत्यये इत्यत्र इ इति सप्तम्यन्तं भवति, वर्णग्रहणं भवति, प्रत्यये इत्यस्य विशेषणत्वेन इ इति पठितं, तथा च अत्र यकारादिः इति यकारस्य यकारादिः इत्यर्थः लभ्यते। अन्यत्र नाम यत्र सप्तम्यन्ततया नास्ति तथा वर्णग्रहणम् अपि नास्ति तादृशस्थले इत्युक्ते सप्तम्यन्ततया नास्ति चेदित्यर्थः, तत्र तदन्तविधिः भवति। यथा अचो यत् अजन्तात् धातोः यत् इति। इदानीं वान्तः आदेशः इत्युक्ते कोऽर्थः? यकारादौ प्रत्यये परे वान्तः आदेशः स्यात् इति सूत्रार्थः। तत्र वान्तः नाम अव् आव्। तत्र कस्य स्थाने वान्तः आदेशो भवति? अवादेशः कस्य स्थाने, आवादेशः कस्य स्थाने इति जिज्ञासायां तयोः स्थानिनौ ओदौ तौ इत्युच्यते। तत् कथं निर्णीयते इति चेत् अत्र कैयटमतं भवति। एजोऽयवायावः इति पूर्वसूत्रे अवादेशस्य ओकारः स्थानी, आवादेशस्य च औकारस्थानी इति दृष्टं। तथा च तथैव अत्रापि वान्तयोः अवावोः ओदौ ओदौ ओकारः औकारश्चैव स्थानिनौ इति निश्चीयते। तत्र कैयटमतं न युक्तम् इति नागेशस्य विचारः। वान्तो इ प्रत्यये इति सूत्रे वान्तः इत्युक्तं। वकारः अन्तो यस्य सः वान्तः। न केवलम् अव् आव् वान्तः, किन्तु इव् ईव् उव् इत्यादयोपि सर्वेपि वान्ताः। एवं सति सूत्रस्थेन वान्तपदेन किं ग्राह्यं? कथम् अवावोरेव ग्रहणम् इत्याकाङ्क्षायाम् एजोऽयवायावः इति पूर्वसूत्रे अवावोर्ग्रहणात् अत्रापि तावेव इति निश्चेतुं शक्यते। अस्मिन् सूत्रे वान्तपदस्य अवावौ इत्यर्थं प्रति पूर्वसूत्रसाहचर्यं विनिगमकम्। तथा च यकारादौ प्रत्यये परे अवावौ आदेशौ स्तः इत्यर्थो लभ्यते। पुनः संशयः, यकारादौ प्रत्यये परे वान्तः आदेशः इत्युक्ते अवावौ आदेशौ
इति लब्धं कयोः स्थाने इति पुनः जिज्ञासा भवति तदा पूर्वसूत्रस्य कोऽर्थः इति पर्यालोचनीयम् ओकारस्य अवादेशः औकारस्य आवादेशः इति यथासङ्ख्यसूत्रेण वा स्थानेन्द्रतमसूत्रेण वा तत्र निर्णीयते तदनुसारेण अत्रापि ओदौ तावेव स्थानिनौ इति निर्णेतव्यम् इति कैयटाशयः परन्तु एकसूत्रार्थज्ञानम् अन्यसूत्रार्थज्ञानाधीनम् एकस्य सूत्रस्य अर्थः कः इति जिज्ञासायाम् अन्यस्य सूत्रस्य अर्थः कः इति जिज्ञासा इत्येषा रीतिः अन्यत्र न दृष्टा तस्मात् एजोयवायावः इति सूत्रस्य साहचर्यं भवतु नाम सूत्रस्य अर्थः कः इति पर्यालोच्य वक्तव्यं वान्तो इ प्रत्ययः इति इ प्रत्यये इति सूत्रस्य अर्थः इत्येषा रीतिः अन्यत्र न दृष्टा तस्मात् सा रीतिः अयुक्ता इति नागेशस्य अभिप्रायः तस्मात् अस्मिन् सूत्रे स्थानिनौ कौ इति आकाङ्क्षायाम् ओदौ तौरिति वक्तव्यम् इति वार्तिकादेव ओदौ तौ स्थानिनौ इति निश्चीयते इति नागेशः तत्र वार्तिकमेव तत्र प्रमाणं वान्तादेशस्य ओकारः औकारश्चैव स्थानी इत्यत्र वार्तिकमेव प्रमाणं नाम वाचनिकमिदम् इति स्वीकर्तव्यमिति नागेशाभिप्रायः एतच्च वस्तुतः कैयटस्यापि सम्मतमेव प्रकृतसूत्रे कैयटेनैव तदुक्तं यथा एजोयवायावः इत्यत्र यथासङ्ख्यपरिभाषया अवावोः ओदौ तौ स्थानिनौ इति लिभ्यते अत्र तु यथासङ्ख्यादिनिमित्ताभावात् अवावोः स्थानिनौ कौ इति निर्णेतुं न शक्यते इति तस्मात् ओदौ तौरिति वक्तव्यम् इति वार्तिकबलादेव ओकारस्य अवादेशः औकारस्य आवादेशः यकारादौ प्रत्यये इति निश्चीयते इदानीम् अन्यः कश्चन विचारः गव्यम् इत्यादौ वकारलोपाभावः कथं गोशब्दात् तस्य विकारः इत्यर्थे गोपयसोर्यत् इति सूत्रेण यत्प्रत्यये कृते गो यत् वान्तो इ प्रत्यये इति अनेन सूत्रेण ओकारस्य अवादेशे गव् यत् अत्र अवर्णपूर्वयोः पदान्तयोः यवयोः वा लोपः स्यात् अशिपरे इत्यर्थकेन लोपशाकल्यस्य इति सूत्रेण वलोपः कथं न भवति इति जिज्ञासा तत्र उत्तरं गव् यत् इत्यवस्थायां गव् इत्यस्य पदत्वं नास्ति यचिभम् इति सूत्रानुसारेण यकारादौ अजादौ च प्रत्यये परे भसंज्ञा विधीयते तथा च गव् इत्यस्य भसंज्ञा विद्यते एवञ्च पदसंज्ञायाः अभावात् पदान्तयोः यवयोः विहितो लोपः अत्र न भविष्यति इति इदानीं वान्तो इ प्रत्यये इति सूत्रे तत्र पदकृत्यं विचार्यते इ इति पदं सूत्रे मास्तु वान्तः प्रत्यये इत्येव अस्तु को दोषः इति तथा सति गोभ्याम् इत्यादौ भकारादौ प्रत्यये परेपि अवादेशः प्राप्नोति प्रत्यये एवञ्च तत्र इ प्रत्यये इति इ इति आवश्यकमेव इदानीं प्रत्यये इति पदं किमर्थं वान्तो इ इत्येव सूत्रमस्तु को दोषः इति चेत् यकारादौ यस्मिन् कस्मिन्नपि शब्दे अवादेशः प्राप्नोति यथा गोयानम् इत्यत्र यकारादिः वर्तते यानमिति शब्दः तत्रापि अवादेशः प्राप्नोति इ प्रत्यये इत्युक्तौ तु सदोषो न भविष्यति इदानीं गोर्यूतौ छन्दस्योपसङ्ख्यानम् अध्वपरिमाणे च इति द्वे वार्तिके पठ्येते तत्र अर्थकः इति चेत् गोशब्दस्य यूतिशब्दे परे वान्तादेशः स्यात् वेदे अध्वपरिमाणरूपे अर्थविशेषे लोके वेदे च गोशब्दस्य यूतिशब्दे परे वान्तादेशः स्यात् इति द्वयोः वार्तिकयोरर्थः अत्र एवञ्च गोशब्दात् यूतिशब्दे परे अवादेशे गव्यूतिः इति पदं सिद्ध्यति तत्र छन्दसि वा भवतु लोके वा भवतु इदानीं संशयः
गव् यूति इत्यवस्थायां तत्र गव् इति पदं भवति। एवञ्च हलि सर्वेषाम् इति सूत्रेण वा लोपशाकल्यस्य इति सूत्रेण वा तत्र अवर्णपूर्वस्य वकारस्य लोपः प्राप्नोति पदान्तस्य, सः कथं वार्यते इति जिज्ञासा। तत्र एवं भवति, वान्तो इ प्रत्यये इति सूत्रे वस्तुतः वुवान्तो इ प्रत्यये इति वकारोऽपि प्रश्लिष्टो विद्यते। वान्तः इति पदात् प्राक् कश्चन वकारः अन्तर्हितः विद्यते। तर्हि कथं सः न श्रूयते इति चेत् लोपो व्योर्वलि इति सूत्रेण लुप्तत्वात् सः वकारः न प्रत्यक्षः। तथा च सूत्र वान्तो इ प्रत्यये इति सूत्रस्य अयमर्थः वकारविशिष्टः वकारान्तः आदेशः स्यात् इति। एकस्मिन् वकारे हलि सर्वेषाम् इत्यनेन वा लोपशाकल्यस्य इत्यनेन वा लुप्तेपि द्वितीयः वकारः श्रूयेतैव। यदि सोऽपि न श्रूयेत तर्हि वकारद्वयविधानं व्यर्थं स्यात् इति कृत्वा एकः वकारः श्रूयते इति। सूत्रस्थं वकारप्रश्लेषसहितं वान्तपदमेव गोर्यूतौ छन्दस्य उपसंख्यानमिति वार्तिके अनुवर्तते। वस्तुतः वान्तो इ प्रत्यये इति सूत्रेण यकारादौ प्रत्यये वान्तादेशो विधीयते। तर्हि गव्यूतिशब्दे तत्र वकारविशिष्टवान्तादेशविधानेन किमपि तत्र प्रयोजनं नास्ति। परन्तु तत्र वान्तः वकारविशिष्टः वुवान्तः इति पदमेव लुप्तवकारकं वान्तपदमेव गोर्यूतौ छन्दस्य उपसंख्यानमिति वार्तिके तत्र विनियुज्यते। तत्र कश्चन विचारो वर्तते। वुवान्तो इ प्रत्यये इत्यवस्थायां वुवान्तः इत्यवस्थायां वकारस्य लोपो व्योर्वलि इति सूत्रेण लोपः लुप्तत्वात् न श्रूयते इति खलु उच्यते। अत्र विचारः लोपो व्योर्वलि इति सूत्रेण कथमत्र लोपः वक्तुं शक्यते। यतः लोपो व्योर्वलि इति सूत्रे व्योः इत्यनेन तत्र कारी निर्दिश्यते। वकारः यकारस्य कारी, वलि इति वल् निमित्तं। प्रकृते वुवान्तः इत्यत्र कारी वकारः निमित्तमपि वकारः। एवञ्च एकस्यैव कार्यत्वं निमित्तत्वं च अस्ति। एकस्यैव वकारस्य लोपो व्योर्वलि इति सूत्रे व्योः इति कार्यदले उपात्तः वकारः, वलि इति निमित्तदलेपि अन्तर्भूयः वकारः। एवञ्च कार्यत्वं निमित्तत्वं च एकस्यैव वर्णस्य वकारस्य इति कृत्वा तत्र वकारस्य निमित्तत्वं सामान्यं भवति। कुतः? वलि इति निर्देशः। यथा अन्ये वलः भवन्ति तथा वकारोऽपि। तेषां सर्वेषां वलां सामान्येन निमित्तत्वम् उक्तम्। कार्यत्वं तु वकारस्य विशेषेण विहितम्। एवञ्च तर्हि विशेषेण सामान्यस्य बाधः भवति। एवञ्च उत्सर्गापवादन्यायेन वकारस्य यत् विशेषसिद्धं कार्यत्वं तेन सामान्यसिद्धं निमित्तत्वं बाध्यते। तथा च लोपो व्योर्वलि इति सूत्रेण कथमत्र लोपः वक्तुं शक्यते वकारस्य इति प्रश्नः। तत्र समाधानं भवति, वकारस्य कार्यत्वं विशेषोक्तमपि न अनवकाशम्। यथा अश्रेमा जीरदानुः इत्यादौ आश्रेमा आश्रिव मनिन् तथा जीव रदानु इत्यादि स्थले वकारस्य निमित्त लोपो व्योर्वलि इति सूत्रेण वकारस्य लोपः उच्यते। तत्र वकारस्य निमित्तत्वं यत्र नास्ति तत्र आश्रिव मनिन् इत्यत्र मकारे परे वकारलोपः, तथा जीव रदानु इत्यत्र रेफे परे वकारलोपः। तादृशस्थले वकारस्य कार्यत्वं सावकाशम्। यदि विशेषः अनवकाशः तर्हि एव सामान्यं बाधते, न तु सावकाशेन विशेषेण सामान्यस्य बाधः भवति। तत्र बाध्यबाधकभावं किञ्चित् विचारयामः।
ब्राह्मणाः भोज्यन्तां माठरकौण्डिन्यौ परिवेविषाताम् इति वाक्यद्वयम्। तत्र प्रथमवाक्यप्राप्तं माठरकौण्डिन्ययोः ब्राह्मणत्वात् माठरकौण्डिन्ययोः भोजनं द्वितीयवाक्योक्तेन परिवेषणेन बाध्यते। न हि भोजनपरिवेषणे भोजनं परिवेषणं च एककर्तृकतया युगपत् सम्भवति। यदा भोजनं कश्चित् करोति तदैव परिवेषणं स एव करोति इति न भवति। यदि माठरकौण्डिन्यावपि भोज्येयातां तर्हि परिवेषणवाक्यं सर्वथा निरवकाशं स्यात्। तथा च ब्राह्मणभोजनवाक्यं तु अन्यब्राह्मणेषु सावकाशं। ब्राह्मणाः भोज्यन्ताम् इत्युक्ते माठरकौण्डिन्याभ्यां ये अन्ये ब्राह्मणाः ते भोज्यन्ताम् इत्यर्थः वक्तुं शक्यते। एवञ्च असम्भवपूर्वकं निरवकाशत्वं बाधबीजं दृष्टम् ईदृशे उदाहरणे। ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय दीयताम् इति वाक्यद्वये प्रथमवाक्यप्राप्तं कौण्डिन्यसम्प्रदानकं दधिदानं द्वितीयवाक्योक्तेन तक्रदानेन बाध्यते। यद्यपि दधिदानात् पूर्वं पश्चाद् वा तक्रदानं सम्भवति तथापि न हि लोके ईदृशवाक्यस्थले दधिदान दृश्यते। ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय इति श्रुत्वा कौण्डिन्याय तक्रमेव कश्चित् ददाति, न तु तस्मै दधि दीयते। दधिदानं तु अन्यब्राह्मणेषु सावकाशं, तस्मात् तदेव उत्सर्गवाक्यं। तक्रदानं कौण्डिन्ये एव सावकाशं, तस्मात् सः अपवादः। उत्सर्गवाक्ये अनुष्ठिते अपवादवाक्यस्य सम्भवे सत्यपि अपवादेन उत्सर्गस्य बाधः एव लोके दृश्यते। प्रकृते लोपो व्योर्वलि इत्यत्र सर्वेषां वनां निमित्तत्वं वकारस्य कार्यत्वम् इत्येवं वाक्यद्वये कल्पिते। प्रथमवाक्यप्राप्तं वकारस्य निमित्तत्वं द्वितीयवाक्योक्तेन कार्यत्वेन कुतो न बाध्यते? कार्यत्वस्य निमित्तत्व अनाक्रान्ते अश्रेम इत्यादौ सावकाशत्वात् इति तदुत्तरम्। निमित्तत्व अनाक्रान्ते अश्रेम इत्यादौ कार्यत्वं सावकाशं, तस्मात् सावकाशेन अपवादेन नाम अथवा सावकाशेन विशेषेण सामान्यस्य बाधः न भविष्यति इत्युक्तम्। यथा तक्रकौण्डिन्यन्याये पश्चात् पूर्वं वा सावकाशेन तक्रदानेन दधिदानं बाध्यते, एवमत्रापि निमित्तत्वेन कार्यत्वं कुतो न बाध्यते? तत्र सावकाशमपि तक्रदानं विशेषविहितमिति कृत्वा नाम पश्चाद् वा पूर्वं वा सावकाशं भवति तक्रदानं, तेन सावकाशेन तक्रदानेन विशेषविहितेन यथा तक्रकौण्डिन्यन्याये तक्रकौण्डिन्यसन्दर्भे दधिदानं बाध्यते, एवमत्रापि भवतु इति चेत् पश्चात् पूर्वं वा यत् सावकाशत्वं न तावता बाधाभावः भवति। किन्तु यदि तदप्राप्तियोग्ये आचारितार्थं भवति, तदप्राप्तियोग्ये आचारितार्थं यदि भवति तर्हि पूर्वं पश्चाद् वा सावकाशत्वे सत्यपि बाधो भवत्येव। तादृशस्थलेष्वेव तक्रकौण्डिन्यन्यायः भाष्यकारेण सञ्चारितः। प्रकृते तदप्राप्तियोग्ये इत्युक्ते निमित्तत्व अनाक्रान्ते स्थले कार्यत्वस्य चारितार्थ्यं वर्तते, तस्मात् न कार्यत्वेन निमित्तत्वं बाध्यते। इदानीं तक्रकौण्डिन्यन्यायमधिकृत्य किञ्चित् विचारयामः। अयं न्यायः तक्रकौण्डिन्यन्यायः अनवकाशविषयो भवति, विधेयविषयश्च भवति। कथं न्यायस्य अनवकाशविषयता इति चेत् जगत् अण् इति स्थिते अतः उपधायाः इति सूत्रेण उपधावृद्धिः, तद्धितेष्वचामादेः इति सूत्रेण आदिवृद्धिश्च युगपत् प्राप्नोति। तत्र यद्यपि आदिवृद्धेः पूर्वं वा पश्चाद् वा उपधावृद्धिः कर्तुं शक्यते, तथापि सत्यपि सम्भवे बाधनं भवति। यथा ब्राह्मणेभ्यो दधि दीयतां
तक्रं कौण्डिन्याय इत्युक्ते तक्रदानं दधिदानस्य निवर्तकं भवति लोके एवं प्रकृतेपि उपधावृद्धिं बाधित्वा आदिवृद्धिः प्रवर्तते इत्याशयकं भाष्यं विद्यते तद्धितेष्वचामादेः इति सूत्रे। तत्र स्पष्टमुक्तं नाप्राप्ते दधिदाने तक्रदानम् आरभ्यते तत्प्राप्त आरभ्यमाणं बाधकं भवति इति। येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधकं भवति इति वचनं समर्थयति तक्रकौण्डिन्यन्यायः इति ततो ज्ञायते। तद् अप्राप्तियोग्ये आचारितार्थ्यं यत्र अस्ति तत्रैव येन नाप्राप्तिन्यायः तक्रकौण्डिन्यन्यायो वा प्रवर्तते इति ततः ज्ञातुं शक्यते। इदानीं तक्रकौण्डिन्यन्यायः विधेयविषयः इति कथं ज्ञायते? न हि लोपोव्योर्वलीति सूत्रेण वकारस्य निमित्तत्वं विधीयते। यदि वकारस्य निमित्तत्वं विधेयं तर्हि विशेषविहितेन कार्यत्वेन सामान्यविहितं निमित्तत्वं बाध्यते इति वक्तुं शक्यते। नित्यं कौटिल्ये गतौ इति सूत्रे भाष्ये विधेयविषयतया स न्यायः प्रवर्तितः। नाम तक्रकौण्डिन्यन्यायः विधेयविषयो भवति न तु अनुवादविषयः। नित्यं कौटिल्ये गतौ इति सूत्रे भाष्यात् इति सूत्रे सूत्रस्थभाष्यात् अयं विषयः ज्ञातुं शक्यते। तथा हि धातोरेकाचो हलादेः क्रियासमभिहारे यङ् नित्यं कौटिल्ये गतौ लुपसदचर जप जभ दह दश गृभ्यो भावगृहायाम् इति सूत्रत्रयेण यङ् विधीयते। तत्र वार्तिकद्वयं पठ्यते। उत्तरयोश्च विग्रहेण विशेषासंप्रत्ययात् नित्यग्रहण अनर्थक्यं क्रियासमभिहारे च नैतेभ्यः इति च। तत्र प्रथमवार्तिकाशयः कः? जङ्गम्यते इत्यादि यङन्तप्रयोगे सति यः अर्थविशेषः प्रतीयते कुटिलं गच्छति इत्यादि वाक्यप्रयोगे सति सः न प्रतीयते। तथा च गमनकौटिल्यविवक्षायां यङन्तप्रयोगः एव कर्तव्यः न वाक्यम्। एवञ्च सूत्रे नित्यग्रहणम् अनावश्यकम् इति नित्यग्रहण अनर्थक्यं विशेष असम्प्रत्ययादिति। द्वितीयवार्तिकाशयः अत्र पूर्ववार्तिकात् विशेष असम्प्रत्ययादित्यनुगृह्यते तथा च चकारेण अनुगृह्यते। तथा च लुपसदादिभ्यः धातुभ्यः क्रियासमभिहारे यङ् नैव उत्पद्यते। कुतः? विशेष असम्प्रत्ययात्। क्रियासमभिहारे च नैतेभ्यः इति चकारेण विशेष असम्प्रत्ययादित्यनुगृष्टं। न हि जञ्जप्यते इति प्रयोगात् भृशं जपति इत्यादिरर्थविशेषः प्रतीयते। जञ्जप्यते इत्यादि यगन्तप्रयोगात् हि जपगर्हः प्रतीयते न तु जपस्य भृशत्वं। तथा च भृशं जपति इत्यर्थे जञ्जप्यते इति यङन्तप्रयोगनिवारणार्थं नाम भावगर्हायामेव यङ् इत्यर्थसिद्ध्यर्थं तत्र नित्यग्रहणम् अनावश्यकं नित्यग्रहणानर्थक्यम् इति। कौडिल्यविशिष्टे गृहाविशिष्टे च अर्थे यदा गत्यर्थकाः लुपादयश्च धातवः वर्तन्ते तदा तेभ्यः यङ् इति द्वितीय-तृतीयसूत्राभ्यां विधीयते। ताभ्यां हि कौडिल्यगर्हारूपावर्थविशेषौ न विहितौ किन्तु कौडिल्ये भावगर्हायाम् इत्येवम् अनूद्य यङ् प्रत्ययो विधीयते। क्रियासमभिहारविशिष्टे अर्थे यदा यो धातुः वर्तते तदा तस्मात् यङ् इति प्रथमसूत्रेण अपि क्रियासमभिहाररूपम् अर्थविशेषम् अनूद्य यङ् विहितः न तु अर्थविशेषः अत्र विहितः। यदि अनुवादविषयेपि येन नाप्राप्तिन्यायस्य तक्रकौण्डिन्यन्यायस्य वा सञ्चारः स्यात् तर्हि क्रियासमभिहारे नैतेभ्यः इत्येव वार्तिका कृता उक्तं स्यात्। किमुक्तं? क्रियासमभिहारे च नैतेभ्यः इति चकारसहितं प्रयुक्तं। लुपसदादिभ्यः भावगर्हायां यङ् विधीयते। सर्वेभ्यः धातुभ्यः क्रियासमभिहारे यङ् विधीयते। तत्र
लुपसदादिभ्यः अन्यत्र भावगृहायां विहितस्य यङः अचारितार्थ्यात् क्रियासमभिहारे यङः अभावार्थं नित्यग्रहणम् अनावश्यकम्। एवञ्च तक्रकौण्डिन्यन्यायमनाश्रित्य चकारमुच्चार्य वार्तिककृता अयं विषयः प्रतिपादितः। तस्मात् ज्ञायते अनुवादविषये तक्रकौण्डिन्यन्यायस्य सञ्चारः नास्ति इति। वार्तिके वकारप्रश्लेषः। इदानीं यकारादौ प्रत्यये परे कुत्रापि पदसंज्ञायाः अभावात् सूत्रे वकारप्रश्लेषस्य सूत्रीयोदाहरणेषु प्रयोजनं नास्ति। एतदुक्तं गव्यमित्यत्र तत्र अपेक्षा नास्ति। अतः सूत्रे वकारप्रश्लेषः मास्तु। गव्यूतिशब्दनिष्पादक वार्तिके खलु तत्र वकारलोपवारणम् आवश्यकं। तस्मात् वार्तिके एव वकारप्रश्लेषः अस्तु इति। यथा तथा हि गोर्यूतौ उ छन्दस्य उपसंख्यानं तत्र छकारात् प्राक् वकारः प्रश्लिष्यते। लोपोव्योर्वलि इत्यनेन वकारलोपे गोर्यूतौ छन्दस्य उपसंख्यानम् इति लभ्यते। इदानीं तत्र सूत्रे वा भवतु वार्तिके वा भवतु वकारप्रश्लेषम् आश्रित्य गव्यूतिपदे वकारलोपः वार्यते सर्वैः। अत्र नागेशः कथयति वकारप्रश्लेषः अनावश्यकः इति। तथा हि लोपोव्योर्वलि इति सूत्रे भाष्यकृता वकारः प्रत्याख्यातः। यदि वकारप्रश्लेषः अस्ति तर्हि लोपोव्योर्वलि इति सूत्रेण लुप्तत्वात् सः न श्रूयते इति खलु तत्र उच्यते। परन्तु लोपोव्योर्वलि इति सूत्रेण वकारलोपः वक्तुं न शक्यते। कुतः? लोपोव्योर्वलि इति सूत्रे भाष्यकृतः व्योः इत्यत्र वकारस्य प्रत्याख्यानं कृतं। तदनुसारेण वस्तुतः अस्य सूत्रस्य वलिपरे यकारस्य लोपः इत्येव अर्थः भवति भाष्यकाररीत्या। तस्मात् यः वकारः प्रश्लेषणीयः तस्य लोपोव्योर्वलि इति सूत्रेण वक्तुं न शक्यते भाष्यकाररीत्या। तर्हि गव्यूतिपदे लोपशाकल्यस्य इति सूत्रेण वा हलिसर्वेषाम् इति सूत्रेण वा वकारलोपः प्राप्नोति। तर्हि तस्य समाधानं किं यदि वकारप्रश्लेषो नाश्रीयते इति चेत् तत्र नागेशः कथयति गोर्यूतौ छन्दस्य उपसंख्यानम् इति वार्तिकेन छान्दसं गव्यूतिपदं खलु निष्पाद्यते। सर्वे विधयः छन्दसि विकल्पेन भवन्ति इति वचनं वर्तते। अतः लोपशाकल्यस्य इति वा हलिसर्वेषामिति वा सूत्रेण यद्विधीयते तस्य छान्दसे गव्यूतिपदे अप्रवृत्तिः इति स्वीकर्तुं शक्यते। अस्तु, छान्दसे गव्यूतिपदे लोपविधायकसूत्रस्य अप्रवृत्तिः अस्तु। अध्वपरिमाणे च इति अन्येन वार्तिकेन लोकेपि तत्र गव्यूतिपदं निष्पाद्यते खलु। तत्र कथं वकारलोपो नास्ति इति चेत् य एव छान्दसः गव्यूतिशब्दः स एव लोके अर्थविशेषे नाम अध्वपरिमाणरूपे अर्थविशेषे संज्ञात्वेन विनियुज्य रूढिमागतः। इदानीं धातोस्तन्निमित्तस्यैव इति सूत्रं पठामः। एचोयवायावः वान्तोयि प्रत्यये इति सूत्राभ्याम् एचः वान्तः इयि प्रत्यये इति पदान्यनुवर्तन्ते। एवञ्च इ प्रत्यये धातोः तन्निमित्तस्यैव एचः वान्तादेशः स्यात् इति सूत्रार्थः। लव्यम् अवश्यलाव्यम् इत्युदाहरणम्। ओयते औयत इति प्रत्युदाहरणम्। अत्र विचारः तन्निमित्तस्यैव इति सूत्रमस्तु, धातोस्तन्निमित्तस्यैव इति मास्तु। धातोः इति पदं किमर्थम्? धातोः इति पदस्य अभावे यकारादौ प्रत्यये परे तन्निमित्तस्यैव एचः वान्तादेशः स्यात् इति सूत्रार्थः भवति।
तदा वान्तो इ प्रत्यये तन्निमित्तस्य इत्येव सूत्रितं स्यात्। पृथक् सूत्रकरणम् एवकारश्च वृथा स्यात्। यदि च यकारादौ प्रत्यये परे प्रातिपदिकस्य तन्निमित्तस्यैव एचः वान्तादेशः स्यात् इति सूत्रार्थः विवक्षितः, तदा गो यत् नौ यत् इत्यादौ ओदौ तयोः यत्प्रत्ययनिमित्तकत्व अभावात् तत्र सूत्रं न प्रवर्तेत। किञ्च आङ् वेञ् यक् ते नाम ओयते इति परिनिष्ठिते पदे आङ् उपसर्गः वेञ् इति धातुः तत्र लट् लकारे तप्रत्यये तस्य एकारादेशे सार्वधातुके यक् इति यक् प्रत्यये आ वेञ् यक् ते। इदानीं यक् प्रत्ययं निमित्तीकृत्य वकारस्य सम्प्रसारणे आ ऊ य ते आ ऊयते अत्र वान्तो इ प्रत्यये इत्यनेन अवादेशः प्राप्नोति। कुतः? तन्निमित्तस्यैव इति नियमेन प्रातिपदिकस्थले एव अतन्निमित्तव्यावृत्तिः सिद्ध्येत्। तथा च धातुस्थले अतन्निमित्तस्यापि अवादेशः प्राप्नोति। तस्मात् धातुपदम् आवश्यकमेव। इदानीं सिद्धे सत्यारभ्यमाणः योगः नियमाय भवति इति न्यायेन धातोः तन्निमित्तस्य इत्येव सूत्रमस्तु। लिव्यम् इत्यादौ वान्तो इ प्रत्यये इत्यनेनैव वान्तादेशः सिद्धः। तथा च वान्तो इ प्रत्यये इत्यनेनैव सिद्धे वान्तादेशे आरभ्यमाणः अयं योगः नियमाय सम्पद्यते। एवकारं विनैव नियमत्वे सिद्धे एवकारः व्यर्थः। तत्र इदमुत्तरं धातोस्तन्निमित्तस्य इति चेत् सूत्रं तर्हि यद्यपि नियमसूत्रत्वं सिद्ध्येदेव तथापि धातोः एचः वान्तादेशश्चेत् तन्निमित्तस्यैव इति नियमाकारः भवितुमर्हति। तन्निमित्तस्य वान्तादेशश्चेत् धातोः एचः एव इत्येवमपि नियमाकारः। एवं द्विधा नियमाकारसम्भवे विनिगमनविरहात् यदि कदाचित् तन्निमित्तस्य वान्तादेशश्चेत् धातोः एच एव इति नियमस्वरूपं गृह्येत तर्हि दोषः आपद्येत। को दोषः? इदानीं बभ्रू शब्दात् यत् प्रत्यये आदिवृद्धौ ओर्गुणः इति गुणे बाभ्रो यत् इत्यवस्थायां बाभ्रव्यः वान्तादेशे बाभ्रव् य इत्यादौ तत्र बाभ्रव्यः इति रूपम् इष्टं, परन्तु वान्तादेशः न सिद्ध्येत्। कुतः? एवकारे कृते तु कुतः इत्युक्ते द्वितीयः नियमाकारः अस्माभिः धातोः एचः एव इति नियमाकारः स्वीकृतः। इदानीं सूत्रे एवकारः अस्ति चेत् धातोरेचः वान्तादेशो भवति चेत् तर्हि तन्निमित्तस्यैव इति यत्र एवकारसम्बन्धः आवश्यकः तत्रैव सूत्रकारेण एवकारः प्रयुक्तः इति कृत्वा द्वितीयं नियमस्वरूपं नैव भविष्यति। तथा च बाभ्रव्यः इति वान्तादेशः सिद्ध्यत्येव। ओयते इति प्रत्युदाहरणं न युक्तम्। अत्र बहिरङ्गपरिभाषयैव तत्र अवादेशो वारयितुं शक्यते। औयत इत्यत्र तु अनेनैव सूत्रेण दोषो वारणीयः, आवादेशो वारणीयः। तथा हि वेञ्धातोः कर्मणि लङि लटि तप्रत्यये यगि सम्प्रसारणे आडजातीनाम् इति आडागमे आ उ य त इत्यवस्थायाम् आडश्च इति सूत्रेण एकादेशः वृद्धिः तथा च औ य त इति सिद्ध्यति। अत्र औकारस्य आडश्च इति सूत्रेण यः एकादेशः औकारः सः यकारादिप्रत्ययनिमित्तकः नास्ति इति कृत्वा
तत्र धातोस्तन्निमित्तस्यैव इति सूत्राभावे तत्र आवादेशः प्राप्नोति। तस्मात् धातोः एचः वान्तादेशश्चेत् तन्निमित्तस्यैव इति सूत्रसत्वात् अत्र दोषो नास्ति इति कृत्वा औयता इति प्रत्युदाहरणमेव।